गृध्रनासिका मन्त्रवादिनी ललिता भारद्वाजस्य एकमात्रा पुत्री। आबाल्यात् नरहरौ तस्याः विशेषप्रीतिः आसीत्। भरद्वाजः वाणिज्यार्थं नगरं गतवान्। तत्काले ललिता 12 वर्षीया आसीत्। 5 वर्षाभ्यन्तरे भरद्वाजः लक्षशः रूप्यकाणि सम्पादितवान्। नगरे श्रेष्ठवणिक्त्वेन प्रसिद्धः अभवत् च। नरहरिः कस्यचित् कृषिकस्य पुत्रः। ललिता तु सङ्कल्पितवती आसीत् यत् नरहरिः एव परिणेतव्यः इति। कस्मैचित् कृषिकपुत्राय वराय स्वपुत्रीं दातुं न इच्छति स्म भरद्वाजः। सः पुत्रीं बहुधा बोधितवान्, तथापि ललितायाः मनः न परिवृत्तम्। अन्ते भरद्वाजः विवाहविषये वार्तालापं कर्तुं नरहरेः ग्रामं गतवान्। निराशया प्रत्यागत्य सः क्रोधेन पुत्रीम् उक्तवान्, तं नरहरिं विस्मरतु भवती, सः भवत्याः पतिः भवितुं नार्हति कदापि इति। एतत् श्रुत्वा ललिता नितरां खिन्ना जाता। तदा ललितायाः माता पृष्टवती, किं कोपवचनेन ग्रामे किं प्रवृत्तम् इति। तदा भरद्वाजः उक्तवान्, मासद्वयात् पूर्वम् एव नरहरिः ग्रामं त्यक्तवान् अस्ति। इदानीं सः ग्रामस्य पूर्वस्यां दिशि स्थिते अरण्ये सरोवरस्य पार्श्वे कुटीरं निर्माय वसति इति श्रूयते। सः इदानीं न कुटुम्बजनान् पश्यति, न मित्रैः सह सम्भाषणं करोति। सर्वे वदन्ति यत् सः सन्न्यासी जातः इति। तादृशाय पुत्रीं दातुं कथं वा शक्येत इति। एवं चेत् तस्मै पुत्रीं दातुं न शक्यते एव सर्वथा इति उक्तवती तदीया पत्नी। सा पुत्रीं सान्त्वनस्वरेण उक्तवती, भवत्याः पिता युक्तम् एव कथयति। नरहरेः मतिविकलता स्यात्, अन्यथा मातापितरौ विहाय सः अरण्ये किमर्थं वा वसेत्? अन्यैः सह किमर्थं वा वार्तालापं न करोति? तं विस्मरतु भवती इति। मातुः कथनं श्रुत्वा ललिता रोदनम् आरब्धवती। रात्रौ अपि सा रुदती एव आसीत्। किमर्थं नरहरिः गृहं त्यक्तवान् स्यात्? किं सः वस्तुतः अपि विरक्तः जातः स्यात्? अथवा अनिर्वचनीयं कष्टं किमपि प्राप्य गत्यान्तराभावात् एवं कृतवान् स्यात्? नरहरेः मेलनात् एव वस्तुस्थितिः ज्ञायेत इति चिन्तयित्वा सा निश्चितवती यत् नरहरिणा मिलित्वा वस्तुस्थितिः ज्ञातव्या इति। एवं निश्चित्य सा मातापितरौ गाढनिद्रायां निमग्नौ दृष्ट्वा रात्रौ एव एकाकिनी गृहात् निर्गता। अनन्तरदिने आदिनम् अन्विष्य सायंकालसमये सा नरहरेः कुटीरं प्राप्तवती। नरहरिः सरोवरस्य तीरे उपविष्टवान् आसीत्। ललितां दृष्ट्वा नरहरिः नितराम् आश्चर्यचकितः। ललिता तस्य पार्श्वे उपविशन्ती पृष्टवती, किम् एषः अकाले अरण्यवासः? किं सन्न्यासः गृह्यते? उत कस्यचित् विषये अस्ति भवतः कोपः इति। एतेषाम् उत्तरं किमपि अयच्छन् नरहरिः कोपेन अवदत्, किमर्थं भवती एकाकी अत्र आगता इति। आवयोः विवाहस्य विषये वार्तालापं कर्तुम् इति निस्सङ्कोचम् उक्तवती ललिता। विवाहसम्भावना अस्तङ्गता। भवती झटिति इतः निर्गच्छतु इति कोपेन एव उक्तवान् नरहरिः। न गच्छामि, कारणं ज्ञात्वा एव गमनं चिन्तयामि। गृहं परित्यज्य किमर्थम् अत्र वासः क्रियते इति भवता वक्तव्यमेव इति सानुरोधम् उक्तवती ललिता। कारणं न उच्यते मया सर्वथा।
स्वहितं यदि इष्यते तर्हि इतः निर्गच्छतु भवती इति रोषेण उक्त्वा वेगेन उत्थाय कुटीरं प्रविश्य द्वारं पिहितवान् नरहरिः। अनन्यगतिका ललिता रुदती ततः प्रस्थिता। सूर्यास्तः जातः। अन्धकारः प्रसृतः। अन्धकारसमये अरण्ये स्थितिं स्मरन्ती सा उपरि आकाशं दृष्टवती। तत्र कृष्णमेघाः दृश्यन्ते स्म। अचिरात् एव मेघगर्जनं श्रुतम्। विद्युतः स्फुरिताः। वृष्टिबिन्दूनां पतनम् अपि आरब्धम्। अग्रे गमनम् असाध्यम् एव इति निश्चित्य ललिता दैवेनैव प्रतिनीयमाना इव नरहरेः कुटीरं प्रत्यागतवती। कुटीरं प्राप्य द्वारशब्दः कृतः। कापि प्रतिक्रिया न दृष्टा। वातायनद्वारयोः मध्यतः काचित् प्रकाशरेखा दृष्टा। प्रकाशरेखा यतः आगच्छति तस्मिन् द्वारसन्धौ सा दृष्टिं प्रसारितवती। अन्तः कटस्य उपरि एकः गृध्रः दृश्यते स्म। एतस्मात् नितरां भीता सा कम्पमाना पतिता विसंज्ञा जाता च। प्रातः द्वारम् उद्घाट्य आगतः नरहरिः पतितां विसंज्ञां ललितां दृष्टवान्। दिग्भ्रान्तः सः प्रथमोपचारेण तां सचेतनां कृतवान्। प्रकृतिस्था सा नरहरिः पृष्टवती। रात्रौ भवान् कुत्र गतः आसीत्? कटे कश्चन घोरगृध्रः दृश्यते स्म इति। एतत् श्रुत्वा नरहरिः दीर्घं निःश्वस्य उक्तवान्, अहो, भवती गृध्ररूपं दृष्टवती एव। गृध्ररूपरहस्यं भवत्या न ज्ञायेत इति मम अपेक्षा आसीत्। किन्तु कथञ्चित् भवती तत् रूपं दृष्टवती एव। अतः तां कथां विस्तरेण श्रावयामि तावत्। मासद्वयात् पूर्वम् अहं भवत्या मेलितुम् इच्छन् नगरं प्रति गमनसमये अरण्यमार्गेण गच्छन् आसम्। यावत् अहं न्यग्रोधारण्यं प्राप्तवान् तावता अन्धकारः प्रसृतः। तत्र एकं कुटीरम् आसीत्। तस्य पुरतः काचित् विकृतरूपा महिला उपविष्टवती आसीत्। तस्याः शरीरं कृष्णवर्णीयम्। नासिका घृध्रनासिका सदृशी। केशाः ताम्रवर्णीयाः। कम्बलसदृशं वस्त्रं धृतवती सा केशप्रसाधनं कुर्वती आसीत्। मां दृष्ट्वा सा उक्तवती, अहो, चिरकालानन्तरं युवकस्य दर्शनम्। भोः सुन्दरांग, कुत्र गमनं भवतः इति। अहं भीतिमिश्रितस्वरेण उक्तवान्, अहं मम भाविपत्न्या मेलितुं गच्छन् अस्मि। एवं भाविपत्न्याः दर्शनार्थं नगरं प्रति गमनं किमर्थम्? अहम् अस्मि तरुणी, माम् एव परिणयतु। तेन पत्नी अत्रैव प्राप्ता भविष्यति इति हसन्ती उक्तवती सा कुरूपिणी। मां सुन्दराङ्गम् उक्तवती सा भवती एव। स्वमुखं कदापि दर्पणे दृष्टं वा भवत्या? गृध्रनासिका कज्जलराशिः भवति। मम मुखात् अप्रयत्नेन एते शब्दाः निर्गताः। एतत् श्रुत्वा सा नितरां क्रुद्धा जाता। मां गृध्रनासिकां वदन् भवान् मम अपमाननं खलु कृतवान्? अतः रात्रौ प्रतिदिनं गृध्रः भवतु भवान्। दिने मानवः सन् विविधयातनाः अनुभवतु नाम इति उक्त्वा सा कांश्चन मन्त्रान् उच्चारितवती। तदा मया ज्ञातं यत् एषा काचित् मन्त्रवादिनी अस्ति। माम् उद्दिश्य मन्त्रप्रयोगं कृतवती अस्तीति। तथापि अहं ताम् उपेक्ष्य अग्रे गतवान्। किन्तु यदा रात्रिः आगता तदा मम शरीरे तापः उत्पन्नः। अहं गृध्ररूपं प्राप्तवान्। वृक्षस्य कस्यचित् उपरि उपविश्य मया रात्रिः यापिता। प्रातः मानवरूपं प्राप्तवान् अहं मन्त्रवादिनी समीपं गत्वा पश्चात्तापं प्रकटयन् क्षमां प्रार्थितवान्। शापात् मुक्तिः चापि प्रार्थिता मया। तथापि तया निराकरणं प्रदर्शितम्। सर्वं मम ललाटलिखितम्।
मम रहस्यं कोऽपि न जानीयात् इति मम अपेक्षा आसीत्। अतः अहम् एव एकान्ते वसन् कथञ्चित् कष्टं सहमानः अस्मि इति। सर्वं श्रुत्वा ललिता नरहरिं कथञ्चित् शापमुक्तं करिष्यामि अथवा प्राणान् वा पणीकरिष्यामि इति निश्चित्य मन्त्रवादिनीम् अन्विष्य ततः निर्गतवती। यदा सा मन्त्रवादिनी गृहं प्राप्तवती तदा सायंकालः जातः आसीत्। मन्त्रवादिनी मञ्चस्य उपरि उपविश्य चणकान् खादन्ती आसीत्। ललिता औरसभगिनी इव व्यवहरन्ती तस्याः पार्श्वे उपविश्य किं भगिनि किम् एतत् भोजनसमये चणकखादनेन किम् एतादृशप्रवृत्तितः एव एवं कृशा जाता अस्ति भवति इति उक्तवती। अविद्यमानं सम्बन्धं कल्पयन्ती प्राचीनबन्धुः इव एवं मत्पार्श्वे उपविष्टवती भवती का इति कोपेन पृष्टवती मन्त्रवादी। मां भगिनीं भावयतु भवती। मम आवुत्तः का गतः इति मन्त्रवादिन्याः कण्ठे मालाकारेण हस्तौ स्थापयन्ती पृष्टवती ललिता। विवाहभाग्यं मम जीवने का? अहम् आजीवनम् एवम् एव कन्यका एव इति सविषादम् उक्तवती मन्त्रवादिनी। किमर्थम् एवं निर्वेदः? विवाहः किं भवत्याः जीवने गगनकुसुमायते? यः युवकः भवत्यै रोचते तस्य मनः मन्त्रशक्त्या परिवर्तयितुम् अर्हेत् एव खलु भवती इति हसन्ती उक्तवती ललिता। अन्त तदेव असाध्यं जातमस्ति। हिमालयतः आगतात् कस्माच्चित् मान्त्रिकात् मया परपीडनार्थं मन्त्रः ज्ञातः। किन्तु देवमन्त्रं मनःपरिवर्तकमन्त्रम् इङ्गितज्ञानमन्त्रं वा अहं प्राप्तुं न शक्तवती। यतः तावता सः जलप्रवाहे अदृश्यतां गतः आसीत् इति खेदम् उक्तवती मन्त्रवादिनी। अत्रान्तरे समीपस्थात् गुल्मात् एकः सकण्टकवराहः आगतः। एकं मन्त्रम् उच्चार्य पाषाणं क्षिप्त्वा मन्त्रवादिनी तं गोधिकां कृतवती। अपूर्वम् एतत्, अहो अपूर्वम् इति करताडनपूर्वकम् उक्त्वा ललिता भगिनी किं भवती एतां पूर्वरूपं प्राप्येत् इति पृष्टवती। न शक्यते। प्रतिशमनमन्त्रम् अहं न जानामि। मन्त्रबलात् जन्तूनां नीचतरं जन्म प्रापयितुम् अहम् अर्हामि, न तु पूर्वतनं रूपं प्रापयितुम्। किन्तु आत्मानं तु यथेच्छं रूपं प्रापयितुं पूर्वरूपं प्राप्तुं च शक्नोमि इति उक्तवती मन्त्रवादिनी। ललिता पृष्टवती इतः परम् एतस्य जन्तोः घृध्रिकारूपम् एव शरणम् उत मरणानन्तरं वा पूर्वजन्मजातिप्राप्तिः सम्भवेत् इति। एतस्य एतत् एव जन्मशरणम् यावत् अहं जीवामि। मम मरणानन्तरम् एतेन पूर्वजन्म प्राप्येत। मन्त्रवादिनः मरणस्य अनन्तरं तदीयमन्त्राणां शक्तयः क्षीणाः भवन्ति इति उक्तवती मन्त्रवादिनी। क्षणकालानन्तरं ललिता उक्तवती भगिनी किं कृत्रिमबान्धव्येन भवती मम भ्रातृजाया भवतु मम अग्रजः भवतीं परिणेष्यति इति। किं तत् सत्यम्? अद्यावधि मां कुरूपिणीं ज्ञात्वा सर्वे तरुणाः तिरस्कृतवन्तः। भवत्याः अग्रजः वस्तुतः अपि किं मां परिणयेत् इति आतङ्केन पृष्टवती मन्त्रवादिनी। असत्यं किमर्थं वदेयम्? सौभाग्यम् उदितं भावयतु भवती। किञ्चित् मुनिः मम अग्रजाय शापं दत्तवान् आसीत् यत् सुन्दरी कापि परिणीता चेत् भवतः शिरः शतधा भग्नं भविष्यति इति। अतः एव मम अग्रजः अद्यापि अविवाहितः तिष्ठति। योग्यवध्वाः अन्वेषणं वयं कुर्वन्तः आस्म।
सौभाग्यात् अद्य भवती लब्धा अतः एव दर्शनमात्रेण मया भवत्यां बन्धुभावः प्राप्तः इति उक्तवती ललिता। सन्तुष्टा मन्त्रवादिनी अहो कुरूपम् अपि सौभाग्याय एव जातम् शुभस्य शीघ्रम् इदानीम् एव भवत्याः अग्रजस्य समीपं गच्छाव इति उक्त्वा गन्तुं सिद्धा जाता। अलं त्वरया मम अग्रजः भवत्यै रोचेत वा न वा इत्यपि चिन्तनीयं खलु अतः आदौ भवत्या सह द्रष्टव्यः यदि सः सम्मतः स्यात् तर्हि विवाहः चिन्तयितुं शक्यः इति उक्तवती ललिता। तदापि युक्तमेव अहं शुकरूपेण भवत्या सह आगच्छामि यदि भवत्याः अग्रजः सम्मतः भवति तर्हि तत्रैव निजरूपं प्राप्स्यामि इति उक्त्वा मन्त्रवादिनी शुकरूपं प्राप्य ललितयाः स्कन्धे उपविष्टवती। ललिता झटिति कण्ठविमर्दनेन तां मारयित्वा तदीयौ पक्षौ उन्मूल्य क्षिप्तवती। अनन्तरं शुकशवम् उन्नीय नरहरिकुटीरं प्रति प्रस्थितवती। कुटीरप्राप्तिसमये रात्रिः जाता आसीत्। नरहरिः गृध्ररूपेण तत्र आसीत्। ललिता शुकशवं गृध्रसमीपे क्षिप्त्वा सा गृध्रनासिका मन्त्रवादिनी मृता अस्ति। मया सा उपायेन मारिता। इदानीं भवान् मन्त्रबन्धः मुक्तः अस्ति इति उक्तवती। शापात् मुक्तिं प्राप्य मानवरूपं लब्ध्वा सन्तुष्टः नरहरिः ललिताम् उक्तवान् भवत्या मह्यं पुनर्जन्म प्रदत्तम् एतदर्थम् अधर्मणः अहं न जाने कदा ऋणात् मुक्तः भवेयम् इति तदा ललिता मन्दहासपूर्वकम् उक्तवती परस्परं ऋणबन्धः ययोः भवति तौ एव पतिपत्नी भवतः इति भवान् किं न जानाति इति कथा समाप्ता।